नमो नमः सर्वेभ्यः शुभ रात्रि। सांख्यस्य चर्चा प्रचलति इति हेतु षड्दर्शनेषु सांख्यदर्शनमपि आस्तिकदर्शनम् अस्माभिः श्रूयते। तस्य प्रणेता भगवान् कपिलाचार्यः वर्तते। सांख्यदर्शने अभी ईश्वर प्रणिधानम् एवं मोक्ष प्राप्ति कथम भवति इत्यपि प्रतिपादितमस्ति। किन्तु अत्र तु मया श्रीमद्भगवद्गीतायाः द्वितीयाध्याये सांख्ययोगाध्याये सांख्यशब्दस्य कोऽर्थः तस्मिन् विषये मया किञ्चित् उच्यते। सांख्य इत्यस्य अर्थः ज्ञानम्। द्वितीयोऽध्यायः सांख्ययोगः अर्थात् ज्ञानयोगः। ज्ञानम् इति शंकराचार्य महाराजैः स्वकीयभाष्ये सांख्य नाम ज्ञानम् इति प्रतिपादितमस्ति। सांख्ययोगस्य प्रारम्भे संजयः कथयति, शोकाग्रस्तः अर्जुनः कथयति भगवान् श्रीकृष्णं प्रति, यत् कथम अहम युद्धं करिष्यामि। अतएव भगवता श्रीकृष्णेन उक्तं, त्वं तु शूरः रणभूम्यां शूरवीरता प्रदर्शनीया, न तु विषादादिकं प्रदर्शनीयं। कथं मोहः समुत्पन्नः। कारणं मोहः समुत्पन्नेन न स्वर्गस्य प्राप्तिर्भविष्यति, न यशः प्राप्तिर्भविष्यति। अतएव हे पार्थ, क्लेब्यं मास्मगम पार्थ नैतत्त्वय्युपपद्यते। नपुंसकतायाः त्यागो विधेयः। एवं हृदयस्य तुच्छता दुर्बलता सर्वं त्यक्त्वा उत्तिष्ठ परन्तप, त्वं स्थिरो भव, उत्तिष्ठो भव। अर्जुन कथयति पुनः, कथं रणभूम्याम् अहं भीष्मपितामहेन सह द्रोणाचार्येण सह अहं युद्धं करिष्यामि। एतौ द्वौ मम पूजनीयौ गुरुजनौ, तेषाम् एव हननं कृत्वा बहु पापं भविष्यति। अतएव तौ द्वौ पूजनीयौ गुरुजनौ, तेषां मारणेन तु श्रेष्ठमस्ति भिक्षाचरणम्। भिक्षावृत्तिद्वारा मम जीवन निर्वाहनं भवतु, किन्तु एतेषां सर्वेषां गुरुजनानां वडिलबन्धूनां नाशकरणेन किमपि राज्यादिकं भोगादिकं यदि प्राप्तं भविष्यति तदा अहं नेच्छामि। अतएव अहं न जानामि कि मम कृते किं योग्यम्।
मम कृते युद्धं योग्यं वा युद्धस्य त्यागः योग्यः। अतएव मम कापुरुषवत् स्वभावः सञ्जातः। मोहाचित मोहितचित्तयुक्तो अहम् अधुना पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयस्यात् तन्निश्चितं ब्रूहि तन्मे। मम कृते यत् कल्याणकारकम्, अहं तु अधुना मूढचेता अस्मि। मम कृते यत् कल्याणकारकं साधनं तद् अधुना हे कृष्ण त्वं कथय। अहं तव शिष्योऽस्मि, तव शरणे आगतोऽस्मि, अतएव माम् उपदिश। कारणं किं? धनधान्येन सम्पूर्णं परिपूर्णं निष्कण्टकं राज्यं यदि प्राप्यते चेत् तेन राज्येन किं? किन्तु तस्मिन् अवसरे अपि पश्चात्तापो भविष्यति। अतएव अहं युद्धं कर्तुं नेच्छामि इति स्पष्टम् उक्त्वा न योत्से इति गोविन्द उक्त्वा तूष्णीं बभूवः। स्पष्टम् उक्त्वा अर्जुनः तूष्णीं स्थितः। तस्मिन् अवसरे भगवता श्रीकृष्णेन ईषत् हास्यपूर्वकम् उक्तं यत् हे अर्जुन, किमर्थं त्वं यस्य शोकस्य करणं योग्यं नास्ति तस्य त्वं शोकं करोषि। अतएव ये मृताः, ये त्यक्तप्राणाः एवं येषां प्राणाः न गताः तेषां कृते ज्ञानी जनाः शोकं नैव कुर्वन्ति। अतएव त्वं शोकं मा कुरु। जीवात्मा शरीरधारी अस्ति। शरीरेव बाल्यावस्था, युवावस्था, वृद्धावस्था शरीरेव प्राप्यते। अतएव ये धीरपुरुषाः सन्ति ते मोहिताः न भवन्ति। पुनः भगवान श्रीकृष्ण कथयति, हे कुन्तीपुत्र अर्जुन, सुखम दुःखम शीतोष्णम तत्सर्वं संयोग वियोगादिकम् इंद्रिय विषयो संयोगादिकम् उत्पत्ति विनाश लयादिकं तत्सर्वम् अनित्यमस्ति। अतः हे भारत, तेषां सहनं त्वं कुरु। धीरपुरुषाः ये सन्ति ते सुखं नाम किं, दुःखं नाम किम् इति सर्वं ते जानन्ति। एवं इंद्रिय
विषयसंयोगेन ते व्याकुलाः न भवन्ति। तेव मोक्षपात्रं भवति। असत्पदार्थे सत्ता नास्ति, सत्पदार्थस्य अभावोऽपि नास्ति। अतएव तत्त्वज्ञानी ये पुरुषाः सन्ति ते सत् असत् किम् इति ते जानन्ति। सर्वं नाशवान् अस्ति। यत्किमपि दृश्यते जगत् तत्सर्वं नष्टं भवति। अविनाशी यत्किमपि दृश्यते अविनाशी केवलं परमात्मा एव, तस्य विनाशः कदापि न भवति, न कोऽपि समर्थः तस्य विनाशं कर्तुम्। अप्रमेय नाशरहितमस्ति, नित्यस्वरूप जीवात्मापि नाशरहितम् अस्ति। सर्वाणि शरीराणि नाशवन्तः सन्ति। अतएव शरीरस्य नाशो भवति किन्तु आत्मनः नाशो न भवति। अतएव त्वं युद्धं कुरु। आत्मा न अन्यते। ये आत्मा मृतो भवति तादृशं ये जानन्ति ते किमपि न जानन्ति। कारणम् आत्मनः न तु मृत्युर्भवति, न तस्य हननं भवति वा न कोऽपि आत्मनः नाशं कर्तुं शक्यते। अयम् आत्मा यस्मिन् कस्मिन्नपि काले न जन्म गृह्णाति न मृत्यु, तस्य न मृत्यु भवति, न समुत्पन्नो भवति, न सत्तावान् भवति। अयम् आत्मा अजन्म नित्य शाश्वत एवं पुरातनोऽयम् आत्मा वर्तते। शरीरस्य हननं भवति किन्तु तथापि आत्मनः हननं न भवति। हे पार्थ, ये पुरुषाः आत्मा नाशरहितं सन्ति ते जानन्ति अजन्मा अव्यय आत्मा अस्ति इति। ये पुरुषाः जानन्ति नाशरहितोऽयम् आत्मा इति ये पुरुषाः जानन्ति ते कथम् अन्येभ्यः हन्तुम् इच्छन्ति वा हननं कर्तुम् इच्छन्ति। आत्मा तु यथा कीदृशोऽयम् आत्मा तर्हि यथा वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति परो नराणि। जीर्णं वस्त्रं यथा कोऽपि पुरुषः त्यजति एवं नूतनवस्त्रग्रहणं करोति, तथैव जीवात्मापि पुरातनं शरीरं त्यक्त्वा नूतनशरीरं प्राप्नोति। आत्मा कीदृशोऽयम् आत्मा? नैनं छिन्दन्ति शस्त्राणि, नैनं दहति पावकः, न चैनं क्लेदयन्त्यापो, न शोषयति मारुतः। न शस्त्रात् छेत्तुं शक्यते, न अग्नितः दहनं कर्तुं शक्यते, न जले गलनं कर्तुं शक्यते, न पवनद्वारा तस्य शोषणं कर्तुमपि न शक्यते, शुष्क कर्तुमपि न शक्यते।
अयमात्मा अच्छेद्योयम अदाह्योयम अक्लेद्योयम असोस्य एव च नित्य सर्वगतस्थाणु अचलोयम सनातन। आत्मा अयमात्मा अच्छेद्यः अदाह्यः अक्लेद्यः असोस्यः नित्य सर्वव्यापी अचल स्थिर सनातन रूपोयम आत्मा वर्तते। अतएव विकार रहितः अस्ति, अव्यक्तः अचिन्त्यः। एतादृशोऽयं हे अर्जुन आत्मा अस्ति। अतएव त्वं शोकं मा कुरु। शोक उचितं नास्ति। त्वं यदि विचारयसि यत् आत्मा जन्म गृह्णाति मृत्युरपि आत्मनः भवति, अतएव तव मनसि शोकः संजायते, किन्तु न योग्योऽयं शोकः। कारणं जन्म मृत्यु निश्चितमस्ति, मृतस्य जन्म निश्चितमस्ति। अतएव शोककरणस्य अत्र कारणम् एव नास्ति। त्वं शोकं मा कुरु इति। अतएव त्वं शोकं त्यक्त्वा युद्धं कुरु। केचन जनाः विरलाः पुरुषाः आश्चर्यवत् अस्य आत्मनः दर्शनं करोति, आश्चर्यवत् तस्य वर्णनं करोति, आश्चर्यवत् तस्य श्रवणं केचन विरलपुरुषाः कुर्वन्ति। एवं आश्चर्यवत् अस्य आत्मनः दर्शनं विरलपुरुषाः कुर्वन्ति। अवध्योऽयम् आत्मा वर्तते। सर्वेषां शरीरे, समस्त प्राणिनां शरीरे अयम् आत्मा निवसति। अतएव समस्त प्राणिनां कृते शोकः न कर्तव्यः। प्राणधारी जनानां कृते शोकः न कर्तव्यः। एवं स्वधर्म किमस्ति। त्वं तु क्षत्रियः। क्षत्रियः कदा भययुक्तो न भवति। क्षत्रियाणां कृते धर्मयुक्त युद्धमेव कल्याणकारकं कर्तव्यमस्ति। हे पार्थ, क्षत्रियः यदा युद्धं करोति तदा कल्याणरूप स्वर्गस्य द्वारं स्वयमेव उद्घाटितो भवति, द्वारस्य उद्घाटनं भवति। तथापि त्वं युद्धं न करिष्यसि चेत् स्वधर्मस्य त्यागो भविष्यति। एवं कीर्तिः अपि गमिष्यति, पापादिकमपि भविष्यति। अतएव त्वं यदि युद्धं करिष्यसि तदा कीर्तिर्प्राप्तिर्भविष्यति, गौरवस्य प्राप्तिरपि भविष्यति। अपकीर्ति कदा भविष्यति? यदा त्वं क्षत्रधर्मस्य पालनं न करिष्यति तदा अपकीर्तिर्भविष्यति। अपकीर्तिस्तु मरणादपि अधिकाधिकं वर्तते। अतएव त्वं युद्धार्थं सज्जो भव। युद्धात् विमुखैर्न भव्यम्। तव ये वैरिणः सन्ति ते तव सामर्थ्यस्य
निन्दां करिष्यन्ति। एवम् अनेकधा वचन कुवचनद्वारा ते तव उपालम्भं ते करिष्यन्ति। तस्मात् अधिकं दुःखं किं भविष्यति। यदि त्वं युद्धे तव मरणं भविष्यति तदा स्वर्गस्य प्राप्तिर्भविष्यति। संग्रामे यदि विजयप्राप्तिर्भविष्यति तदा तु भूमण्डलस्य राज्यम् आगमिष्यति, उपभोगादिकं त्वं करिष्यसि। अत एव हे अर्जुन, युद्धाय कृतनिश्चयः त्वं निश्चयं कुरु एवं सज्जो भव युद्धार्थम्। सुख दुःख समय कृत्वा लाभालाभो जयाजयो ततो युद्धाय युद्धोत्सव पापम अवाप्स्यसि। जय विजयादिकं लाभ हानि हान्यादिकं लाभ अलाभादिकं सुख दुःखादिकं सर्वं समानमेव मत्वा त्वं युद्धार्थं सज्जो भव, कटिबद्धो भव। यदि त्वं युद्धं करिष्यसि तदा पापस्य भाग न भविष्यसि। हे पार्थ, ज्ञानयोगस्य विषये कर्मयोगस्य विषये कर्मबन्धनं त्यक्त्वा त्वं कर्मबन्धनात् मुक्तो भविष्यसि। अतएव जन्म मृत्यु रूपी महान भयमस्ति, तस्मात् भयात् त्वं मुक्तो भविष्यसि। कर्मयोगे निश्चयात्मिका बुद्धिं संस्थाप्य विचारं कृत्वा युद्धार्थं त्वं निश्चयो भव। अतएव त्वं युद्धार्थं सज्जो भव। कर्म एव त्वं कुरु कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भू मा ते संगोऽस्त्वकर्मणि। कर्मणि एव तव अधिकारः, फले अधिकारो नास्ति। अतः त्वं कर्मफलस्य हेतु भव, किन्तु फलापेक्षारहितो भूत्वा कर्तव्यबुद्धियुक्तं कर्म त्वं कुरु। कर्म अहं नैव करिष्यामि, युद्धरूपी कर्म अहं नैव करिष्यामि, तादृशी या आसक्ति, तस्मात् तस्याः आसक्त्याः शीघ्रमेव नाशो भवतु। हे धनंजय, आसक्तिं त्यक्त्वा सिद्धि एवं असिद्ध्यां समबुद्धिं संस्थाप्य योगे स्थित्वा कर्तव्य कर्म त्वं कुरु। समत्वम् एव योग उच्यते, समत्वं योग उच्यते इति भगवान् श्रीकृष्णः कथयति। पुनः अग्रे भगवान् श्रीकृष्णः कथयति, फलस्य हेतुः अर्थात फलापेक्षी जनः दयापात्र रूपोऽस्ति। पापपुण्यं तस्मात् त्वं मुक्तो भव। समत्व रूपी योगे त्वं संलग्नो भव। समत्व योग रूप योगे यः मानवः संलग्नो भवति
तदेव मानवः कर्मबन्धनात् विमुक्तो भवति। कारणं समबुद्धियुक्त जनः ज्ञानी जनः कर्मतः समुत्पन्नं फलस्य त्यागं कृत्वा जन्मरूपी बन्धनात् मुक्तो भवति। निर्विकार परमपद प्राप्तिर स करोति। अतएव त्वं युद्धार्थं सज्जो भव। तादृशानि वचनानि श्रुत्वा अर्जुनः कथयति, अधुनापि मम संशयः न नष्टः। स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव। स्थितधिः किं भाषते भाषेत प्रभाषेत किमासीत् व्रजेत किम्। हे केशव, समाधि अवस्थायां परमात्मना प्रदत्ता या स्थिर बुद्धि, तादृशः यः पुरुषः तस्य लक्षणं किमस्ति। स्थिरबुद्धिपुरुषः कया रीत्या वदति, कया रीत्या उपविशति, कया रीत्या प्रचलति, तस्य आचरणं कीदृशमस्ति भगवान् कथयति। हे पार्थ, यावत् कोऽपि पुरुषः मनसि सर्वकामनां त्यक्त्वा आत्मना एव सन्तुष्टो भवति, स एव स्थितप्रज्ञ उच्यते। दुःखस्य प्राप्तिर्भवति तदा मनसि उद्वेगो न आयाति। संपूर्ण निस्पृहः यः मानवः एवं रागभयक्रोधस्य यस्य नाशो संजातः, तादृशः मुनिरूपः स्थिरबुद्धिः उच्यते। यः पुरुषः सर्वत्रैव स्नेहरहितः, शुभ अशुभादिकं यत्किमपि आगच्छति तस्मात् प्रसन्नो भवति, न द्वेषं करोति, न प्रसन्नो भवति, सैव स्थिरबुद्धि युक्तो जनो वर्तते। यदा कुर्मः स्वाङ्गस्य संकोचं करोति, सर्वाणि इन्द्रियाणि तादृशरूपेण यः पुरुषः स्वशरीरे आकृञ्चयन्ति, एवं यस्य इन्द्रियाणि वशीभूतानि सन्ति सैव पुरुषः स्थिरबुद्धि वर्तते। एवं इंद्रिय वशीभूत पुरुषः न कुत्रापि आसक्तियुक्तः भवति। आसक्ति केवलं परमात्मनि एव साक्षात्कारे एव यस्य वर्तते। साक्षात्कार परमात्मनः प्राप्त्यानन्तरं लेशमात्र कुत्रापि आसक्तिर्यस्य नास्ति। आसक्ति नाशेन किं भवति। आसक्तिनाशेन स्वभावस्य परिवर्तनं भवति। एवं मन उपरि विजयप्राप्तिर्भवति। समस्त इंद्रियाणि समाहितचित्तानि ध्यानस्थानि भवन्ति भगवती। कारणम् इंद्रिय वशीभूतानि अधुना संजातानि यस्य पुरुषस्य स एव पुरुषः स्थिरबुद्धिः इति उच्यते।
विषयचिन्तनं ये पुरुषाः कुर्वन्ति तेषां मनसि आसक्तीनां जन्म भवति। आसक्तिधारणेन विषयकामनायाः समुत्पन्ना भवति। विषयकामना एव विघ्नरूपाः सन्ति। तस्मात् क्रोधस्य जन्मो भवति। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशात् प्रणश्यति। क्रोधात् मूढता याति, मूढतातः स्मृति भ्रष्टा भवति, स्मृतिविभ्रमात् भ्रमो जायते। अतएव ज्ञानस्य नाशो भवति, बुद्धिनाशः अपि भवति। एवं ज्ञाननाशे बुद्धिनाशे पुरुषस्य पतनं भवति। अतएव तादृशः जनः अंतःकरणस्य आध्यात्मिकप्रसन्नतायाः तादृशः जनेभ्यः न भवति। अंतःकरणप्रसन्नः कदा भवति? तर्हि सर्वेषां दुःखानाम् अभावः यदा भवति, प्रसन्नचित्त कर्मयोगी यदा भवति, एवं बुद्धि परमात्मनि स्थिरा भवति, तदा एव परमात्मनः दर्शनं यः करोति सैव पुरुषः स्थिरबुद्धि उच्यते। निश्चयात्मिका बुद्धि यदा भविष्यति, एवं शान्तबुद्धिर्यदा भविष्यति, शान्तिरेव आगमिष्यति। यदि मानवानां जीवने शान्तिर्नास्ति चेत् सुखमपि नास्ति। यथा वायुः नौ वहति, नौ कर्षयति, तथैव विषयस्य चिन्तनं यदा मानवः करोति तदा इन्द्रियाणि स्वयमेव मनद्वारा कर्षिता भवति। अतएव इन्द्रियकर्षिता भवति, तदा एव पुरुषस्य बुद्धिरपि गच्छति। अतएव ये पुरुषाः इन्द्रियरूपी सुख, विषय सुख त्यक्त्वा संगृहीत अर्थात विषय इंद्रिय सुखम त्यक्त्वा ये इंद्रिय निग्रहं कृत्वा कार्यं ये कुर्वन्ति तेषां जनानामेव बुद्धिः स्थिरा भवति। यथा समस्त प्राणिनां कृते रात्रि समाना अस्ति, नित्य ज्ञानस्वरूप परमानंद प्राप्त्यर्थं स्थितप्रज्ञ योगी जागृतो भवति रात्र्यामपि। एवं नाशवंत शारीरिक संसारिक सुख से प्राप्त्यां सकल प्राणिमात्र तस्मिन् अवसरे जागरन्ति, जागरूकाः भवन्ति। किन्तु परमात्मन तत्त्वं ज्ञात्वा मुनिजनाः तस्मिन् रात्रौ जागरणं कुर्वन्ति। समाना एव रात्रि, तेषां कृते सर्वापि रात्र्यः समानाः सन्ति। यथा समुद्रेषु नैका नद्यः
प्रविशन्ति किन्तु समुद्रः विचलितो न भवति। तद्वत् सर्वभोग उपस्थितौ यस्य प्रज्ञा स्थिरा स्थित प्रज्ञः यः पुरुषः न विकार मनसि आयाति वा उत्पन्नो विकारो भवति। शांत पुरुषः यः वर्तते भोगस्य इच्छां यः न करोति सकल कामना ममता अहंकार स्पृहा दि सर्वं येन त्यक्तं केवलं शांति एव अपेक्षते। तादृशी शांति मनसि संस्थाप्य ब्रह्मणि एव स्थिरो यः भवति कदापि मोहयुक्तो न भवति। एवं अंतकालपर्यन्तं ब्राह्मी एव स्थित्यां स्थिरो भूत्वा ब्रह्मानन्दस्य यः प्राप्तिं करोति स एव पुरुषः स्थिर बुद्धियुक्तो भवति। इत्येव सांख्ययोगस्य संक्षेपेण मया सारः उक्तः। अधुना सांख्ययोगस्य के विषयाः मुख्यरूपाः सन्ति इत्यस्मिन् विषये किञ्चित् मया निवेद्यते। प्राक्तु अर्जुनस्य कायर्ता एवं भगवान् तस्मिन् विषये भगवतः श्रीकृष्णस्य संवादः अर्जुनस्य कायर्ता एवं भयस्य विश्लेषणता कृता वर्तते। तदनन्तरम् अर्जुनस्य शरणागतिः आपतिता। अर्जुनेन शरणागतभावादिकं सर्वं संस्थाप्य भगवन्तं श्रीकृष्णं प्रति उक्तं शिष्यस्तेऽहं साधिमां त्वां प्रपन्नम्। सांख्ययोगस्य विषयः प्रारम्भो सञ्जातः। कः सांख्ययोगी वर्तते। तदनन्तरम् आत्मज्ञानस्य प्रारम्भो जातः। आत्मा कीदृशो वर्तते। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक। आत्मनः स्वरूपं कीदृशमस्ति इति सर्वं प्रतिपादितं। तदनन्तरं तव कृते शोक न योग्यः इत्यपि सर्वं प्रतिपादितम्। एवं प्रलोभनमपि प्रदत्तं। यदि तव मरणं भविष्यति तदा स्वर्गस्य प्राप्तिर्भविष्यति। यदि विजयप्राप्तिर्भविष्यति तदा सम्पूर्ण इयं पृथ्वी भवद् हस्ते आगमिष्यति। कर्मयोगः अपि भगवान् श्रीकृष्णेन उक्तः। कर्म एव त्वं कुरु। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। कर्म एव श्रेष्ठम् अस्ति। कर्मस्तु करणीय एव। स्वकीय कर्म कृत्वा फलस्य अपेक्षा न धारणीया इत्यपि उपदिष्टम्। तदनन्तरं स्थिरबुद्धेः मानवस्य लक्षणं किमस्ति एवं तस्य महिमा कीदृशोऽस्ति इत्यपि सर्वं प्रतिपादितमस्ति। अर्थात् स्थितप्रज्ञः मानवः कीदृशोऽस्ति इति सर्वं सांख्ययोगं प्रदर्श्य भगवता श्रीकृष्णेन द्वितीयाध्याये सम्पूर्णरीत्या ज्ञानम् अर्जुनं प्रति प्रदत्तम् अस्ति। नमो नमः सर्वेभ्यः। शुभरात्रि।